श्री परमात्मने नमः। अथ प्रथमोऽध्यायः। धृतराष्ट्र उवाच। धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः। मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच। दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत्। पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः। दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित्कुन्तिभोजश्च शैब्यश्च नरपुङ्गवः। युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः। अस्माकं तु विशिष्टाये तान्निबोध द्विजोत्तमा। नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च। अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम्। From here, please repeat. अयनेषु च सर्वेषु। अयनेषु च सर्वेषु। अयनेषु च सर्वेषु। यथा भागमवस्थिताः। यथा भागमवस्थिताः। यथा भागमवस्थिताः। भीष्ममेवाभिरक्षन्तु। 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 भवन्तः सर्व एव हि। भवन्तः सर्व एव हि। भवन्तः सर्व एव हि। अयनेषु च सर्वेषु। अयनेषु च सर्वेषु। यथा भागमवस्थिताः। यथा भागमवस्थिताः। भीष्ममेवाभिरक्षन्तु। भीष्ममेवाभिरक्षन्तु। भवन्तः सर्व एव हि। भवन्तः सर्व एव हि। अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जनयन् हर्षम्। तस्य सञ्जनयन् हर्षम्। तस्य सञ्जनयन् हर्षम्। कुरु वृद्धः पितामहः। कुरु वृद्धः पितामहः। कुरु वृद्धः पितामहः। सिंहनादं विनद्योच्चैः। सिंहनादं विनद्योच्चैः। Here some people chant it as Simhanadam, Sinhanadam, north and all, but the acceptable pronunciation would be Simhanadam Vinadyochaihi. We will repeat it again. Simhanadam Vinadyochaihi. Simhanadam Vinadyochaihi. Simhanadam Vinadyochaihi. Shankham dadmau pratapavan. Shankham dadmau pratapavan. Shankham dadmau pratapavan. Here again, Shankham dadmau is also an acceptable chanting, but a better chanting would be Shankham dadmau pratapavan. We will repeat this again. Simhanadam vinadyochaihi. Simhanadam vinadyochaihi. Simhanadam vinadyochaihi. Shankham dadmau pratapavan. Shankham dadmau pratapavan. Shankham dadmau pratapavan. Tasya sanjanayan harsham. Tasya sanjanayan harsham. Kuru vriddhah pitamahah. Kuru vriddhah pitamahah. Simhanadam vinadyochaihi. Simhanadam vinadyochaihi. Another point here, it should not, vinadyochaihi, both are alpa prana. There is no mahaprana. Simhanadam vinadyochaihi. Simhanadam vinadyochaihi. Shankham dadmau pratapavan. Shankham dadmau pratapavan. Tasya sanjanayan harsham. Kuru vriddhah pitamahah. Simhanadam vinadyochaihi. Shankham dadmau pratapavan. Tasya sanjanayan harsham. Kuru vriddhah pitamahah. Simhanadam vinadyochaihi. Shankham dadmau pratapavan. Tatah shankhascha bheryascha. Tatah shankhascha bheryascha. Tatah shankhascha bheryascha. Panavanaka gomukhaah. Panavanaka gomukhaah. पणवानकगोमुखाः। सहसैवाभ्यहन्यन्त। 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 सशब्दस्तुमुलोऽभवत्। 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 ततः शङ्खाश्च भैर्यश्च। ततः शङ्खाश्च भैर्यश्च। पणवानकगोमुखाः। पणवानकगोमुखाः। सहसैवाभ्यहन्यन्त। सहसैवाभ्यहन्यन्त। सशब्दस्तुमुलोऽभवत्। सशब्दस्तुमुलोऽभवत्। ततः शङ्खाश्च भैर्यश्च पणवानकगोमुखाः। सहसैवाभ्यहन्यन्त। सशब्दस्तुमुलोऽभवत्। ततः शङ्खाश्च भैर्यश्च पणवानकगोमुखाः। सहसैवाभ्यहन्यन्त। सशब्दस्तुमुलोऽभवत्। ततः श्वेतैर्हयैर्युक्ते। ततः श्वेतैर्हयैर्युक्ते। ततः श्वेतैर्हयैर्युक्ते। महति स्यन्दने स्थितौ। महति स्यन्दने स्थितौ। महति स्यन्दने स्थितौ। माधवः पाण्डवश्चैव। माधवः पाण्डवश्चैव। माधवः पाण्डवश्चैव। दिव्यौ शङ्खौ प्रदध्मतुः। दिव्यौ शङ्खौ प्रदध्मतुः। दिव्यौ शङ्खौ प्रदध्मतुः। ततः श्वेतैर्हयैर्युक्ते। ततः श्वेतैर्हयैर्युक्ते। महति स्यन्दने स्थितौ। महति स्यन्दने स्थितौ। माधवः पाण्डवश्चैव। माधवः पाण्डवश्चैव। दिव्यौ शङ्खौ प्रदध्मतुः। दिव्यौ शङ्खौ प्रदध्मतुः। ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ। माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः। ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ। माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः। पाञ्चजन्यं हृषीकेशः। पाञ्चजन्यं हृषीकेशः। पाञ्चजन्यं हृषीकेशः। देवदत्तं धनञ्जयः। देवदत्तं धनञ्जयः। देवदत्तं धनञ्जयः। पौण्ड्रं दध्मौ महाशङ्खम्। पौण्ड्रं दध्मौ महाशङ्खम्। पौण्ड्रं दध्मौ महाशङ्खम्। भीमकर्मावृकोदरः। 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 पाञ्चजन्यं हृषीकेशः। पाञ्चजन्यं हृषीकेशः। देवदत्तं धनञ्जयः। देवदत्तं धनञ्जयः। पौण्ड्रं दध्मौ महाशङ्खम्। पौण्ड्रं दध्मौ महाशङ्खम्। भीमकर्मावृकोदरः। भीमकर्मावृकोदरः। पाञ्चजन्यं हृषीकेशः। देवदत्तं धनञ्जयः। पौण्ड्रं दध्मौ महाशङ्खम्। भीमकर्मावृकोदरः। पाञ्चजन्यं हृषीकेशः। देवदत्तं धनञ्जयः। पौण्ड्रं दध्मौ महाशङ्खम्। भीमकर्मावृकोदरः। अनन्तविजयं राजा। अनन्तविजयं राजा। अनन्तविजयं राजा। कुन्तीपुत्रो युधिष्ठिरः। कुन्तीपुत्रो युधिष्ठिरः। कुन्तीपुत्रो युधिष्ठिरः। नकुलः सहदेवश्च। नकुलः सहदेवश्च। नकुलः सहदेवश्च। सुघोषमणिपुष्पकौ। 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 अनन्तविजयं राजा। अनन्तविजयं राजा। कुन्तीपुत्रो युधिष्ठिरः। कुन्तीपुत्रो युधिष्ठिरः। नकुलः सहदेवश्च। नकुलः सहदेवश्च। सुघोषमणिपुष्पकौ। सुघोषमणिपुष्पकौ। अनन्तविजयं राजा। कुन्तीपुत्रो युधिष्ठिरः। नकुलः सहदेवश्च। सुघोषमणिपुष्पकौ। अनन्तविजयं राजा। कुन्तीपुत्रो युधिष्ठिरः। नकुलः सहदेवश्च। सुघोषमणिपुष्पकौ। काश्यश्च परमेश्वासः। काश्यश्च परमेश्वासः। काश्यश्च परमेश्वासः। शिखण्डी च महारथः। शिखण्डी च महारथः। शिखण्डी च महारथः। धृष्टद्युम्नो विराटश्च। धृष्टद्युम्नो विराटश्च। धृष्टद्युम्नो विराटश्च। सात्यकिश्चापराजितः। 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 काश्यश्च परमेश्वासः। काश्यश्च परमेश्वासः। शिखण्डी च महारथः। शिखण्डी च महारथः। धृष्टद्युम्नो विराटश्च। धृष्टद्युम्नो विराटश्च। सात्यकिश्चापराजितः। सात्यकिश्चापराजितः। काश्यश्च परमेश्वासः। शिखण्डी च महारथः। धृष्टद्युम्नो विराटश्च। सात्यकिश्चापराजितः। काश्यश्च परमेश्वासः। शिखण्डी च महारथः। धृष्टद्युम्नो विराटश्च। सात्यकिश्चापराजितः। द्रुपदो द्रौपदेयाश्च। द्रुपदो द्रौपदेयाश्च। द्रुपदो द्रौपदेयाश्च। सर्वशः पृथिवीपते। सर्वशः पृथिवीपते। सर्वशः पृथिवीपते। सौभद्रश्च महाबाहुः। सौभद्रश्च महाबाहुः। सौभद्रश्च महाबाहुः। शङ्खान् दध्मुः पृथक् पृथक्। शङ्खान् दध्मुः पृथक् पृथक्। शङ्खान् दध्मुः पृथक् पृथक्। द्रुपदो द्रौपदेयाश्च। द्रुपदो द्रौपदेयाश्च। सर्वशः पृथिवीपते। सर्वशः पृथिवीपते। सौभद्रश्च महाबाहुः। सौभद्रश्च महाबाहुः। शङ्खान् दध्मुः पृथक् पृथक्। शङ्खान् दध्मुः पृथक् पृथक्। द्रुपदो द्रौपदेयाश्च। सर्वशः पृथिवीपते। सौभद्रश्च महाबाहुः। शङ्खान् दध्मुः पृथक् पृथक्। द्रुपदो द्रौपदेयाश्च। सर्वशः पृथिवीपते। सौभद्रश्च महाबाहुः। शङ्खान् दध्मुः पृथक् पृथक्। We will chant the shlokas together, what we have learned today from 11 to 18. अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। तस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः। सिंहनादं विनद्योच्चैः शङ्खं दध्मौ प्रतापवान्। ततः शङ्खाश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत्। ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ। माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः। पाञ्चजन्यं हृषीकेशः देवदत्तं धनञ्जयः पौण्ड्रं दध्मौ महाशङ्खं भीमकर्मावृकोदरः। अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दध्मुः पृथक् पृथक्। With this we will conclude for today. Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om.